ॐ एनाक्षरसमाम्नायमधिगम्य महेश्वरात् कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः। येन धूता गिरः पुंसां वदैः शब्दवारिभिः तमश्चाज्ञानजं भिन्नं तस्मै पाणिनये नमः। वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयम्। योगेन चित्तस्य पदेन वाचां मलं शरीरस्य च वैद्यकेन योपाकरोत्तं प्रवरं मुनीनां पतञ्जलिं प्राञ्जलिरानतोऽस्मि। वृत्तौ भाष्ये तथा धातुनामपारायणादिषु विप्रकीर्णस्य तन्त्रस्य क्रियते सारसङ्ग्रहः। इष्टिपसङ्ख्यानवती शुद्धगणा विवृतगूढसूत्रार्थ व्युत्पन्नरूपसिद्धिर्वृत्तिं काशिका नाम। व्याकरणस्य शरीरं परिनिष्ठितशास्त्रकृत्यमेतावत् शिष्टः परिकरबन्धः क्रियते स्य ग्रन्थकारेण। कित्वविधानप्रेरणम् आरब्धं वर्तते। असंयोगलिटित् इति आरभ्य कित्वं विधीयते। एवम् इदानीम् असंयोगालिटित् इति कित्वम् आरब्धं यदस्ति तत् सन्प्रत्ययस्य कित्वं दृष्टं, क्त्वा प्रत्ययः कित् भवति इत्युक्तम्। इदानीं सूत्रकारः किं करोति, सनः कित्वं विधाय इदानीं लिङ्लकारस्य लुङ्लकारस्य च कित्वं विदधाति। सनः कित्वं विधाय इदानीं लिङ्लुङोः कित्वं विधीयते आचार्येण। सूत्रं किमस्ति, लिङ्सिताव आत्मनेपदेषु, लिङ्सिचौ आत्मनेपदेषु इति पदच्छेदः। लिङ्सिचौ इति प्रथमाविभक्तेः द्विवचनम्, आत्मनेपदेषु इति सप्तमी बहुवचनं। किं किम् अनुवर्तते पश्यामश्चेत्, हलन्तात् इकः झल् कित् इति अनुवर्तते। इको झल् हलन्ताच्च इति आभ्यां सूत्राभ्याम् इकः झल् इति अनुवर्तते, हलन्तात् इत्यपि अनुवर्तते। असंयोगाल्लिटिकित् इत्यतः कित् इति अनुवर्तते। कथं योजयामः, लिङ्सिचौ आत्मनेपदेषु इति। इदानीं पश्यन्तु, लिङ्लकारः कतिविधः अस्ति। लिङ्लकारः लोके लिङ् इति लकारः द्विविधः दृष्टः। समीपाद्धलः आत्मनेपदेषु झलादिः लिङ् झलादिश्च सिच् कितौ भवतः इति उच्यते। वृद्धिः इयं, परन्तु अत्र लिङ्लकारस्तावत् द्विप्रकारकः। विधिलिङ् अथवा सार्वधातुकलिङ्, आशीर्लिङ् अथवा आर्धधातुकलिङ् इति उच्यते। एवं वा? विधिलिङ्लकारस्य सार्वधातुकलिङ् इति व्यवहारः। सार्वधातुकलकारेषु लट् लोट् लङ् विधिलिङ् इति उच्यते। अन्ये लकाराः आर्धधातुकलकाराः इति व्यवहारः सामान्यतया लोके दृष्टः वर्तते। अत्र आशीर्लिङ् तावत् शुद्ध आर्धधातुकलकारः, एवं लिट्लकारश्च। कुतः इति चेत् विधिलिङ् सार्वधातुकमिति व्याकरणेन व्यवहितत्वात् नास्य सूत्रस्य प्रसङ्गः। आशीर्लिङ् इति यदस्ति, आशीर्लिङ् लकारः आर्धधातुकसंज्ञकः कदा भवति अथवा कथं भवति? आशिषि च लिङ्गाशिषि इति सूत्रम्। लिङ्गाशिषि आर्धधातुक लिट् च लिङ्गाशिषि इति सूत्रम्। सः आशीर्लिङ्लकारः यद्वर्तते सः लकारः एव आर्धधातुकसंज्ञकः। इत्युक्ते तत्स्थाने आशीर्लिङ्लकारस्य स्थाने विधीयमानाः आदेशाः ये सन्ति ते सर्वे आदेशाः आर्धधातुकसंज्ञकाः भवन्ति। इत्युक्ते लकारस्य आर्धधातुकसंज्ञा अस्ति इति कारणेन मध्ये विकरणानाम् अभावः आशीर्लिङ्लकारे। विधिलिङ्लकारे तावत् आर्धधातुकसंज्ञा नास्ति इति कारणेन विकरणप्रत्ययाः भवन्ति। इदानीं लिङ्सिचौ आत्मनेपदेषु इति सूत्रम्। एवं वा? आत्मनेपदेषु परतः यः लिङ्
सः किं भवति कित् भवति कदा इकः हलन्तात् इक् समीपात् हल् तस्मात् परः यः झलादि लिङ् इति उच्यते। इदानीं कस्य लकारस्य लकारः तावत् लिङ्लकारस्तावत् द्विविधः इत्युक्तं विधिलिङ्लकारः आशीर्लिङ्लकारः इति। अनयोर्मध्ये कस्य ग्रहणम् अत्र अस्ति इति जिज्ञासायाम् उच्यते विधिलिङ् सार्वधातुकम् इति विकरणेन व्यवहितत्वात् न अस्य सूत्रस्य प्रसङ्गः। विधिलिङ्लकारे किं भवति यः धातुः लकारः अनयोर्मध्ये विकरणप्रत्ययः कश्चन भवति विधिलिङ्लकारे एवं वा? विकरणप्रत्ययः मध्ये भवति इति कारणेन साक्षात् झलादि लिङ् नोपलभ्यते एवं वा? धातोः लकारयोर्मध्ये धातुलकारयोर्मध्ये विकरणप्रत्ययः आपतते इति कारणेन व्यवहितत्वात् इक्समीपात् हलः परः झलादि लिङ् इति वक्तुं न शक्यते विधिलिङ्लकारे मध्ये सर्वे कारणेन सर्वे विकरण प्रत्ययाः जलादिः नास्ति इसीलिए क्या? इसीलिए ना? हाँ जी हाँ जी हाँ जी। बहवः प्रत्ययाः अजादयः अजादि प्रत्ययाः बहवः शप् श उ इत्यादयः ये च सन्ति हलादयः ते झल्वर्णाः न सन्ति एवं वा? उदाहरणार्थं श्नु इति प्रत्ययः श्नु प्रत्ययस्य नु इति अवशिष्यते अथवा श्ना इति ना नकारः झल्वर्णाः न सन्ति। मध्ये यक् श्यन् इति प्रत्ययः सार्वधातुकसंज्ञकः यकारः सोऽपि झल् नास्ति अथवा अजादिः अथवा हलादिः परन्तु न कश्चन विकरणप्रत्ययः झलादिर्वर्तते। अतः साक्षात् विधिलिङ्लकारे तावत् आत्मनेपदेषु परतः झलादिलिङ् इति वक्तुं न शक्यते। यत्र विकरणस्य लोपः भवति अदादिगणे पठितेभ्यः धातुभ्यः यदा विकरणस्य लुक् भवति एवमेव जुहोत्यादिगणपठितेभ्यः श्लू इति भवति तथा लभ्यते इति वक्तुं शक्नुमः खलु। यत्र विकरणस्य लोपः भवति तत्र साक्षात् झलादिलिङ् लभ्यते खलु इति उच्यते। परन्तु तत्र इदं सूत्रं प्रवर्तनीयम् इति नास्ति। तत्र तु सार्वधातुकम् अपित् इति सूत्रेणैव ङित्वं सिद्ध्यति एवं वा? सार्वधातुकम् अपित् सूत्रेण ङित्वं सिद्ध्यति अनेन सूत्रेण कित्वं सत्यं परन्तु कार्यं तु समानम् अस्ति। ङित्वेन यत् प्राप्यते तदेव कित्वात् विधीयते अत्र धातुविषये एवं वा? गुणाभावः प्राधान्येन सम्प्रसारणञ्च तदुभयं सिद्ध्यति ङित्वादेव। अतः लिङ्लकारस्य विकरणलोपेऽपि ङित्वात् गुणाभावः सिद्ध्यति। अतः न विधिलिङ्लकारविषयकम् इदं सूत्रम्। लिङ्सितो आत्मनेपदेषु इत्यस्मिन् सूत्रे लिङ्पदेन कस्य ग्रहणं कर्तव्यम् इति चेत् आशीर्लिङ्गः ग्रहणं कर्तव्यं न विधिलिङ् इति। अवगतं वा? अतः आशीर्लिङ् एव अत्र लिङ्पदेन ग्राह्यः। पर जो वचिस्वपि तो मेरी आवाज आ रही है क्या? हाँ। वो वचिस्वपि यजादीनां किति वाले कार्य तो सिर्फ कित में ही होंगे ना, वो तो गित में नहीं होंगे। हाँ, वहाँ कोई अदादिगण पठित शब्द तो है नहीं, धातु तो है नहीं, लिंग लकार। अच्छा, ओके, ठीक है, ओके, ठीक है ना। वहाँ वचिस्वपि यजादि एते धातवः ये सन्ति, अत्र ये धातवः सन्ति ते इक् समीपात् हलः परः न सन्ति।
हाँ। तादृशाः हम्म। यदि सन्त्यपि तर्हि द्वादिषु पठ्यन्ते। हाँ। एवम् अस्तु। एवं च लिङ्पदेन कस्य ग्रहणं कर्तव्यम् इति तु अवगतम्। अत्र तावत् साक्षात् आशीर्लिङ्गः ग्रहणं कर्तव्यम् इति सिद्ध्यति। इदानीम् अन्या एका चर्चा वर्तते। आत्मनेपदेषु इति लिङ् विशेषणं कथं स्यात्? आत्मनेपदेषु इति का विभक्तिः अत्र? सप्तमी विभक्ति, सप्तमी कः बहुवचन। कः अर्थः सप्तम्याः? आत्मनेपदे परे। सत्यं सत्यं। तस्मिन् इति निर्दिष्टे पूर्वस्य इति आत्मनेपदे परे पूर्वे विद्यमानस्य अथवा पुरतः विद्यमानस्य लिङ्गः कित्वम् इति वक्तव्यम्। एवं वा? इदानीम् एकम् आर्धधातुकस्य उदाहरणं वदन्तु। भूधातोः आशीर्लिङ् किं भवति? भविष्यिष्ट। न भूधातोः आशीर्लिङ् भूधातु परस्मैपदी अस्ति, तदेव उच्यते। भूयात् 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 भूयास्तां भूयासुः इति एवं तस्य। राइट। एवमेव यदि आत्मनेपदेषु उच्यते सेवधातोः कथं भवति? तो सेविशिष्ट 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 सेविशीयास्तां सेविशीरन् इति एवं रूपं सेवधातुः वर्तते। अस्तु। इदानीम् अत्र भूधातोः अथवा सेवधातोः यस्य कस्यापि वा भवतु आशीर्लिङ् इत्युक्ते लकारः, तस्य स्थाने आदेशाः भवन्ति तिप्तचि एवम् आदेशः। आत्मनेपदसंज्ञकाः परस्मैपदसंज्ञकाः। एवं वा? लिङ्लकारस्य लकारस्य स्थाने ये आदेशाः भवन्ति ते एव आत्मनेपदसंज्ञकाः एवं परस्मैपदसंज्ञकाः इति। तस्मिन् परतः लिङ् इति वक्तुं शक्यते वा? झलादिलिङ् इति वक्तुं शक्यते वा? एकम् अन्यम् उदाहरणं प्रस्तोष्यामि। तत्र आत्मनेपदे परे सिच् इति वक्तुं शक्यते वा? आत्मनेपदे परे सिच् इति वक्तुं शक्यते। यतः आत्मनेपदं भिन्नं सिच् भिन्नम्। एवं वा? सिच् प्रत्ययः कस्य स्थाने विधीयते? च्लिलुङि च्लेः सिच्। एवं च च्लि इत्यस्य स्थाने सिच् इति आदेशः विधीयते। लकारस्य स्थाने आत्मनेपदं परस्मैपदम् इति च विधीयते। इदानीं आत्मनेपदे परे सिच् इति वक्तुं शक्यते। एवम् आत्मनेपदे परे लिङ् इति वक्तुं शक्यते वा? मतलब परे नहीं हो सकता, उसका वो होता है ना जो विषय सप्तमी होता है, विषय सप्तमी मान सकते हैं ना। हाँ, यहाँ अत्र तावत् परसप्तमी वक्तुं न शक्यते। अयं क्लेशः। कुतः इति चेत् यदेव आत्मनेपदं तदेव लिङ्। एवं वा? अतः कथं लिङ् आत्मनेपदेषु लिङ् सिचौ आत्मनेपदेषु इति उच्यते। आत्मनेपदेषु लिङ् इति कथं व्यवहारः इति प्रश्नः। आत्मनेपदेषु इति परसप्तमी कथं लिङ्गः विशेषणं भवितुमर्हति? लिङ्गादेशो हि आत्मनेपदम्। लिङ्गः स्थाने यः आदेशः भवन्ति ते आदेशाः एव खलु आत्मनेपदसंज्ञकाः। अतः आत्मनेपदे परे लिङ् इति वक्तुं न शक्यते। कथमत्र आत्मनेपदेषु इति परसप्तम्याः लिङ्पदेन विशेषणम् इति शङ्कां करोति। आत्मनेपदेषु इति परसप्तमी तथा लिङ्गः विशेषणं भवितुमर्हति? लिङ्गादेशो हि आत्मनेपदम्।
सत्यम् अत्र आत्मनेपदेषु इति सिचः विशेषणं न लिङ्गः अवगम्यते वा अत्र तावत् आत्मनेपदेषु इति परसप्तमी या वर्तते सा सप्तमी केवलस्य सिचः विशेषणं करोति आत्मनेपदे परे सिच् इति वक्तव्यम् आत्मनेपदे परे लिङ् इति न अरे तर्हि लिङ्लकारे लिङ् इति लिङ्लकारः आत्मनेपदेषु इत्यनेन अविशिष्टः तर्हि परस्मैपदे आत्मनेपदे इति सर्वत्र इदं सूत्रं प्रवर्तेत एवं वा विशेषणं किमर्थं दीयते आत्मनेपदेषु ये विशेषण किस लिए दिया जाता है ताकि ये अन्यत्र ना जाए केवल इसी विषय में जाए व्यावर्तनार्थं विशेषणं दीयते एवं वा अन्यत्र इदं सूत्रम् अतिप्रवृत्तं न स्यात् इत्येवमर्थं किं क्रियते विशेषणं दीयते तेन अस्मिन् विशेषणे अथवा अस्मिन् विषये इदं सूत्रं प्रवर्तेत अन्यस्मिन् विषये इदं सूत्रं न प्रवर्तेत इति विशेषणेन अतिप्रसङ्गस्य व्यावृत्तिः क्रियते यदि आत्मनेपदम् इति केवलस्य सिचः विशेषणं न लिङ्गः तर्हि लिङ्लकारे इक्समीपात् हलः परः यः लिङ् सः झलादिः लिङ् सः कित् भवति इति उच्यते तर्हि परस्मैपदे आत्मनेपदे इति उभयत्रापि स्यात् दोषः खलु जो लास्ट पॉइंट अब ये विशेषण जो दिया जाता है आत्मनेपदेषु ये लिंग में तो संघटित नहीं होगा क्योंकि आत्मनेपदेषु में परसप्तमी है जो परसप्तमी है वो लिंग का विशेषण हो नहीं सकता क्योंकि लिंग स्वयं आत्मनेपद होता है वो किसी आत्मनेपद के परे रहते ऐसा नहीं होता है या लिंग के बाद कोई आत्मनेपद नहीं होने वाला है लिंग के स्थान में ही आत्मनेपद प्रत्यय होंगे तो एवं स्थिति आत्मनेपदेषु यदि लिंग का विशेषण ना होगा तो इसका मतलब क्या हुआ इक्समीपात् हलः परः झलादि लिंग किं भवति कित् भवति इति सूत्रार्थः तब लिंग का कोई विशेषण न होने के कारण लिंग अगर परस्मैपद में हो या आत्मनेपदी हो हर जगह कित को प्राप्त होने लगेगा कित्वद्भाव हम चाहते हैं सिर्फ आत्मनेपद में हो परस्मैपद में ना हो अगर ये आत्मनेपदेषु विशेषण केवल सिच का होगा न लिंग विशेषण होगा तब ये आत्मनेपद के सिवा वो परस्मैपद में भी होने लग जाएगा तो ये दोष है सत्यम अत्र आत्मनेपदेषु इति सिचः विशेषणं निलिंगः यदि आत्मनेपदेषु इति न विशेष्यते परस्मैपदेषु अतिव्याप्ति स्यात् इति न आशंकनीयम् अब ये परस्मैपद में भी होने लगेगा इसका कोई शंका नहीं करनी चाहिए क्यों किमर्थम इति चेत् परस्मैपदेषु यासुट् इति आगमो भवति लिंगस्ययुट् यासुट् परस्मैपदेषु उदात्तोङ्गिच्च परस्मैपदेषु किं भवति यासुडागमो भवति यासुट् जलाधिरस्ति वा नास्ति अतः अत्र झल् इति विशेषणमस्ति वा इक्समीपात् हलः परः यः झलादि लिङ् झलादि सिच् सः किं स्यात् कित् स्यात् आत्मनेपदेषु इति सूत्रार्थः अत्र झल् इति पदं विशेष्यते लिङ् शब्देन सह यदा लिङ् आशीर्लिङ् झलादिर्भवति झलादिः कदा भवति यदा सीयुट् भवति सीयुट् भवति यदा यासुट् न भवति सीयुट् भवति तदा लिङ् झलादिर्भवति सीयुट् कदा भवति और जब अनिट भी होगा ना इट में तो इडागम भी नहीं होगा कब होगा हाँ अनिट भी होगा और वो झलादि कब होगा जब सीयुट होगा तो सीयुट कब होने वाला है आत्मनेपद में होने वाला आत्मनेपदेषु अवगतं वा झलादि लिंग कदा भवति इति चेत् यदा सीयुट् भवति
यदा इडागमश्च न भवति यदा च सीयुट् भवति सीयुट् च कदा भवति आत्मनेपदेषु एव भवति इत्युक्ते या भीतिः अस्माकम् आसीत् किमिति यदि आत्मनेपदेषु इति विशेषणं लिङ् इत्यस्य न क्रियते तदा परस्मैपदेषु अपि अधिव्याप्तिः स्यात् इति या भीतिः आसीत् सा भीतिः निवार्यते कथम् इति चेत् झल् इति विशेषणं तु वर्तते अत्र परस्मैपदेषु किं भवति यासुट् भवति परस्मैपदेषु यासुटा भाव्यं तच्च न झलादिः झलादित्वा भावात् परस्मैपदेषु इदं सूत्रं न प्रवर्तते यदि प्रवर्तते कुत्र प्रवर्तते झलादि लिङ् यत्र भवति तत्र प्रवर्तते झलादिः लिङ् कुत्र भवति परस्मैपदेषु यदा सीयुट् भवति तदा एव भवति सॉरी आत्मनेपदेषु यदा सीयुट् भवति तदा भवति इत्युक्ते विनापि इदं विशेषणम् आत्मनेपदेषु इति विशेषणं यदा लिङ्गः न क्रियते तदापि न कश्चन दोषः झलादिलिङ् इति वचनात् आत्मनेपदेषु एव इदं सूत्रं प्रवर्तते लिङ् विषये अवगतं वा आशङ्कनीयम् इत्युक्ते आशंका न करणीया आशङ्का न करणीया शकिशङ्कायाम् अस्मात् धातोः अनियत् आन्पूर्वक शकिशङ्कायां यदि आत्मनेपदेषु इति न विशेष्यते परस्मैपदेषु अधिव्याप्तिः स्यात् इति न आशङ्कनीयम् एवं शङ्का न करणीया कुतः परस्मैपदेषु यासुटा भाव्यं तच्च न झलादिः इति परस्मैपदेषु न अधिव्याप्तिः भवति भवतु इदानीं सूत्रार्थं पश्यामः लिङ्सिचावात्मनेपदेषु झल् हलन्ताच्च अन्यथा कित् इत्यत् सर्वम् अत्र अनुवर्तते इगन्तात् नाम इक्समीपात् हलः परौ झलादि लिङ् सिचौ आत्मनेपदेषु परतः कितौ भवतः अत्र मूर्धन्यः न कृतः क्षम्यताम् आत्मनेपदेषु परतः कितौ भवतः इक्समीपात् हलः परौ झलादि लिङ् झलादि सिच् झलादिः लिङ् सिचौ आत्मनेपदेषु परतः कितौ भवतः उदाहरणेन स्पष्टं भवति लिङ्लकारे भिदिर् इति धातुः अत्र किम् अवशिष्यते भिद् इक्समीपात् हल् दकारः तस्मात् परः आशीर्लिङ् झलादिः सः कित् भवति अतः भित्सीष्ट इति भवति एवमेव बुध अवबोधने धातोः भुत्सीष्ट इति भिद धातोः भिद त आत्मनेपदे लिङ्लकारः लिङ्गलकारस्य आत्मनेपदम् किं किं भवति अग्रे भिद त इति स्थिते मध्ये सीयुडागमो भवति लिङ्गः सीयुट् इति तदनन्तरं सुट् तिथोः लिङ्लकार सम्बन्धी तकार थकारयोः सुट् इति आगमो भवति भिद् सीयुट् सुट् त इति एवं स्थितिः अग्रे लिङ्गः सलोपो अनन्त्यस्य तद् न भवति तत्तु सार्वधातुके भवति इदम् आशीर्लिङ् आशीर्लिङ् मध्ये लिङ्गसलोपो अनन्त्यस्य न भवति लोपो व्योर्वलि लोपो व्योर्वलि साधु यकारस्य लोपो भवति भिद् सी स त इति स्थितिः अग्रे अत्र आत्मनेपदेषु लिङ्सितावात्मनेपदेषु इति सूत्रेण इदानीं झलादिलिङ् अस्ति वा एतत् सर्वं सकारादारभ्य अकारपर्यन्तं सीस्त इति एतत् पर्यन्तं सर्वं लिङ् आशीर्लिङ् आत्मनेपदी इदानीं झलादिलिङ् अस्ति इति कारणेन अस्य इक्समीपात् हलः परः झलादिलिङ् आत्मनेपदसम्बन्धी अथवा आत्मनेपदसम्बन्धी इति न वक्तव्यं झलादिलिङ् यदस्ति तस्य कित्वं भवति कित्वमस्ति इति कारणेन कित्वात्
उगन्तलघूपधस्य च इति गुणः प्राप्तः स इदानीं न भवति। भिद् सी स त आदेशप्रत्ययोः इति द्वितीयसकारस्य षत्वं ष्टुत्वं हरीच अस्य चर्त्वं भित्सीष्ट। अवगतं वा? भुत्सीष्ट अत्र केवलम् एकाचोपशोभश् इति विशेषः। एकाचोपशोभश् इति सूत्रेण अस्य ब इत्यस्य भकारादेशः चर्त्वेन धकारस्य तकारः बुध धातुः उत्सीष्ट इति भवति। इदं लिङ्गः उदाहरणं लिङ्सितावात्मनेपदेषु इत्यत्र भुत्सीष्ट एवं भित्सीष्ट सिच् यदा किं भवति तदा किं भवति? भिदिर्धातोः लिङ्लकारे आत्मनेपदे अभित्त इति रूपं। लकारं वदन्ति वा? लुङ्लकारं भिदधातोः अभित्त अभित्त द्विवचनं वो स का लोप हो जाता है। अत्र तावत् सकारस्य लोपो भवति, द्विवचने सकारस्य लोपः न भवति। अभित्त अभित्साताम् अभित्सत अभित्साताम् अभित्सत अभित्ताः अभित्सत् अभित्साताम् अभिध्वम् अभिध्वम् अभित्सि अभित्सि अभित्स्वहि अभित्स्वहि। एवं च भिदधातोः अभित्त इति एकम् उदाहरणं, बुधधातोः अबुद्ध इति उदाहरणम्। अत्र कथं भवति इति पश्यामः। भिदधातोः लुङ्लकारः तस्य आत्मनेपदं मध्ये विकरणप्रत्ययः सिच् चिलिलुङि चिलेः सिच् भिद् सिच् त। इदानीम् आत्मनेपदे परे सिच् अस्ति वा? झलादिरपि वर्तते, अनिट् धातुः अस्ति इति कारणेन। अतः लिङ्सितावात्मनेपदेषु इत्युक्तं तस्मात् गुणाभावः। भेद इति न भवति, भिद् स त इति स्थितिः। अग्रे किं भवति? झलोदात्तः इति अडागमः। आगमः भिद् स त इति स्थितिः। अग्रे झलोझलि इति सकारः। झल्वर्णतकारः त इति आत्मनेपदे तकारः। झलः उत्तरस्य झलि परतः मध्ये विद्यमानस्य सकारस्य लोपो भवति, झलोझलि इति सलोपः। अग्रे अभित्त एवमेव अभित्त। आतां यदा द्विवचनं भवति तदा सकारस्य लोपः न भवति अझल्परकत्वात्। अभित्साताम् अभित्सत इति। एवम् अबुद्ध। अवगतं वा? झगस्ततोऽर्थोऽधः इति सूत्रेण अस्य धकारस्य धकारः प्रत्ययतकारस्य धकारः अबुद्ध इति रूपम्। एवं च लिङ्लकारस्य भित्सीष्ट लुङ्लकारस्य अभित्त इति उदाहरणानि। इक इत्येव इकः समीपात् इक् समीपात् हलः परः झलादिलिङ् झलादिसिच् आत्मनेपदेषु परतः कितौ भवतः इति उक्तं। यदि अस्मिन् सूत्रे इकः इति नोच्यते, हल् समीपात् झलादिलिङ् अथवा हलः परः झलादिलिङ् अथवा झलादिसिच् आत्मनेपदेषु कितौ भवतः इति उच्यते, तर्हि अत्र दोषः स्यात्। इक् समीपात् हलः परः एव स्यात्। अत्र यजधातोः यक्षीष्ट अयष्ट इति रूपम्।
सम्प्रसारणं हि स्यात्। किं स्यात् अत्र यक्षिष्ट पश्यन्तु यतधातोः आत्मनेपदे त लिङ्लकारं लिङ्लकारे आत्मनेपदं यज् सीयुट् सुट् त इति स्थितिः। अग्रे किं भवति लोपो व्योर्वलि इति लोपः। भ्रश्च भ्रश्च भ्रज हाँ भ्रश्च अत्र भ्रज यदि सृज मृज उज। हाँ अत्र यदि अयं सीयुट् झलादिरस्ति इति कारणेन कित्वं स्यात् हाँ तदा तो किति परे संप्रसारण वचिस्सुपीजादीनां किति इति सम्प्रसारणं स्यात्। इदानीं इक्समीपात् हलः परः नास्ति, अत्र अकारसमीपात् हलः परः झलादिस्सिच् एवमस्ति वा? इक्समीपात् हल् तस्मात् परः झलादिस्सन् अस्ति वा तथा? अस्ति नास्ति नास्ति नास्ति। अतः इदं सूत्रम् अत्र न प्रवर्तते। अतः अत्र कित्वं न भवति। कित्वा भावे सम्प्रसारणमपि न। लिङ्सितावात्मनेपदेषु इति कित्वं न भवति, तेन न सम्प्रसारणम्। अग्रे किं भवति? भ्रश्च भ्रश्च इति षत्वं षत्वं तदनन्तरं आदेशप्रत्ययः यक्षिष्ट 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 इति अवगतं वा? यक्षिष्ट अग्रे किं भवति रूपाणि? यक्षिष्ट इति एकवचनं, द्विवचनं बहुवचनं च यक्षीयास्तां यक्षीरन् यक्षिष्ठाः यक्षीयास्थां यक्षीध्वं यक्षीय यक्षीवहि यक्षीमहि यक्षीयास्तां यक्षीरन् यक्षिष्ठाः यक्षीयास्थां यक्षीड्वं यक्षीय यक्षीष्वहि यक्षीष्महि यक्षीवहि होगा। यक्षीवहि यक्षीमहि यक्षीवहि गुणागमः आशीर्लिंग एवं ज्यादा यूज कर भाषा में यूज करते हैं केवल उदाहरण। हाँ हाँ सत्यं। नाम सर्वेषाम् उपयोगः अस्ति। वयं तावत् बहुत्र किं कुर्मः, आशीर्लिङ्गः स्थाने विधिलिङ्ग् प्रयोगः एवं बहुत्र क्रियते। आशीर्लिङ्गः उपयोगः अधिकं भाषाव्यवहारः अत्यन्तः जायते इदानीं। दिनं दिनं यदि वयं संस्कृतं व्यवहरामः तदा एतेषां सर्वेषाम् उपयोगः भवति। संस्कृतव्यवहारेण संस्कृतेन यदा व्यवह्रियते जनैः तदा उपयोगः अस्ति। यदि आत्मनेपदे इति नास्ति, अस्मिन् सूत्रे लिङ् सिचौ इति नेपदेव अस्ति, आत्मनेपदेषु इति नास्ति, तदा अस्राक्षीत् अद्राक्षीत् इति अत्र किं स्यात्? सृजिद्दिशोर्झल्यमकिति इति अमागमो न स्यात्। किमं पश्यामः? अस्राक्षीत् कथं यत्र सृधातुः सृधातोः कोऽयमकारः लुङ्लकारः। ओहो क्षम्यताम्, अत्र सन् इति अन्यथा लिखितं, सन् नास्ति। सृजधातोः लुङ्लकारः मध्ये सिच् प्रत्ययः। तदनन्तरं किं भवति? सृज सिच् तिपः तु इतश्च इति इकारलोपे जाते। सृज स तिप् तिप् इति तकारः। एवं स्थिते किं भवति? सृजिदृशोः झलि अम् अकिति इति एकं सूत्रं वर्तते। सृज अन्य अनयोः किं भवति, अथवा एतयोरङ्गयोः
किं भवति झलादौ प्रत्यये परे अम् इति आगमो भवति। यदि अयं झलादि प्रत्ययः कित् न स्यात् अकिति सृजिदृशोः झलि अम् अकिति अकिति इति शेषणम् इदं कित् न स्यात्। यदि इदं सूत्रं किं लिङ्सितावात्मनेपदेषु इति अस्मिन् सूत्रे आत्मनेपदेषु हि नास्ति तदा अस्य सिचः कित्वं स्यात्। परस्मैपदे अपि कित्वम् अनेन सूत्रेण स्यात् तदा अमागमो न स्यात्। अवगम्यते वा? यदि अस्मिन् सूत्रे आत्मनेपदेषु इति नोच्यते तर्हि सूत्रं परस्मैपदे आत्मनेपदेपि उभयत्रापि प्रवर्तते तदा अत्र अकिति परे इति भिन्नेषु यद् अमागमो विधीयते कित्वं स्यात् तदा अमागमः न स्यात्। इदानीम् आगमे कृते किं भवति सृ अम् ज सुत इति स्थितिः जनादेशो भवति। सृ अ ज स्रज् इति भवति। मदव्रजहलन्तस्य चः इति वृद्धिर्भवति। स्राज् अप्रक्तस्य ईडागमः कस्य आवाज कट हो रहा है एक्चुअली अस्ति सिचो प्रत्यय इति सूत्रेण ईडागमः अप्रक्तस्य प्रकारस्य स्राज आवाज कट हो रहा है मुझे बीच में। एकं निमिषं तिष्ठन्तु। अत्र श्रूयते वा? इदानीं श्रूयते वा? श्रूयते महोदय। एकं निमिषम्। एवं च अमागमे कृते अकारस्य मदव्रजहलन्तस्य चः इति वृद्धिर्भवति। वृद्धौ सत्यां किं भवति स्राज इति भवति। स्रा अडागमः अस्राक्षीत्। अत्र इदं सूत्रं यदि प्रवर्तेत अथवा अस्मिन् सूत्रे आत्मनेपदेषु इति नोच्यते तर्हि किं स्यात् किं न स्यात् सृजिदृशो जल्यमकिति अनेन सूत्रेण अमागमः न स्यात्। अवगतं वा? अस्राक्षीत् एवं अद्राक्षीत् दृशधातोः अद्राक्षीत्। अत्र धातुः इक्समीपा धलः परः सर्वमस्ति। इग् वर्तते तस्मात् परः हल् तस्मात् परः झलादि सिच् सर्वमस्ति परम् अत्र परस्मैपदम् अस्ति आत्मनेपदं नास्ति। दृशधातुविषये तथैव इग् वर्तते तस्मात् परः हल् वर्तते तस्मात् परः झलादि सिच् वर्तते परन्तु परस्मैपदपरे अस्ति न तु आत्मनेपदे। अद्राक्षीत् इत्यत्र यदि हलन्ताद् इति नोच्यते केवलम् इकः परः झलादि लिङ् झलादि सिच् आत्मनेपदेषु किद्भवतः कितो भवतः इति उच्यते। हलन्ताद् इति नोच्यते तदा किं स्यात् चेशीष्ट अचेष्ट इत्यादिष्वपि इदं सूत्रं प्रवर्तेत। अत्र धातुः कः चेशीष्ट इत्यत्र कः धातुः चेशीष्ट
चीचरणे चीचयने हाँ चीचयने इति इगन्तः धातुः हलन्तः धातुः नास्ति इक्समीपात् हल् तस्मात् परः इति नोच्यते अत्र नास्ति अत्र सम्भवः एवं वा अत्र तावत् साक्षात् इक् तस्मात् परः झलादि लिङ् आत्मनेपदविषये अथवा आत्मनेपदी अथवा अत्रापि ची धातोः उत्तरः झलादि सिच् आत्मनेपदेषु सर्वमस्ति परन्तु इक्समीपात् हल् परः नास्ति साक्षात् इक उत्तर एव अस्ति अतः अत्र लिङ्लकारस्यापि कित्वं न भवति सिचः अपि कित्वं न भवति अतः अत्र गुणो जायते चेशिष्ट नो चेत् चिशिष्ट अचिष्ट इति एवं स्यात् अवगतं वा आम् गुणो न स्यात् चेशिष्ट अचेष्ट इत्यादिषु गुणः न स्यात् यदि इदं सूत्रम् अस्मिन् सूत्रे हलन्तादिति नोच्यते अथवा हलन्तादिति नानुवर्तते तर्हि अयं दोषः अवगतं वा आम् झलि इत्येव अत्र यद्यद् अनुवर्तते तस्य सर्वस्यापि प्रत्युदाहरणानि दीयन्ते इक्समीपात् हलः परः झलादिलिङ् इति उच्यते यदि झलादि इति नास्ति तदा किं स्यात् वर्तिशिष्ट अवर्तिष्ट इति उदाहरणानि वर्तिशिष्ट इत्यत्र कः धातुः वृतुवर्तने वृतुवर्तने साधु अस्मात् परः आत्मनेपदे आशीर्लिङ् शिष्ट युट् सुट् सर्वं शिष्ट अस्य इडागमो भवति इडागमे कृते किं भवति झलादिलिङ् नास्ति समीपात् हल् अस्ति वृतु इत्यत्र वृ इति धातुः इक् वर्तते उपधायां तस्मात् परः तकारः वर्तते साधु इक्समीपात् हल् तस्मात् परः लिङ्लकारः सोऽपि आत्मनेपदे अस्ति सर्वमस्ति परन्तु मध्ये इडागमः प्रवर्तितः एवं वा इडागमः अस्ति इति कारणेन अत्र झलादित्वं नास्ति लिङ्गः इति कृत्वा कित्वं न भवति अतः गुणो भवति वर्तिशिष्ट इत्येव रूपम् अवगतं वा एवमेव अवर्तिष्ट इत्यत्रापि वृद्धधातुः सिच् सिच् आत्मनेपदे त सर्वमस्ति अत्र इक्समीपात् हल् तस्मात् परः लिङ् आत्मनेपदे परे सर्वमस्ति परन्तु झलादिर्नास्ति सिच् अतः अवर्तिष्ट इति गुणो भवति अत्रापि गुणो न स्यात् यदि झलिति नोच्यते तर्हि अत्रापि गुणनिषेधः स्यात् अवगतं वा लिङ्सितौ इत्येव किमर्थं केवलम् आत्मनेपदेषु झलादि प्रत्ययः यः भवति तस्य किं भवति कित्वं भवति इति उच्यते तर्हि कुत्र कुत्र स्यात् अतिव्याप्तिः द्वेष्टा द्वेक्ष्यति द्वेष्टा इति किमस्ति इदं लुट्लकारः लुट्लकारे कृते द्विषधातोः लुट्लकारे कृते सर्वमस्ति यत्र झलादिप्रत्ययः अस्ति परन्तु आत्मनेपदे नास्ति अथवा लिङ्लकारः नास्ति अथवा सिच् नास्ति अतः अत्र इदं न भवति अत्र द्वेक्ष्यते इति स्यात् द्वेक्ष्यति इति न पुस्तकेपि अयमेव दोषः मुद्रितः द्वेक्ष्यते इति स्यात् द्वेक्ष्यते होना चाहिए होना चाहिए देखते हैं यतोहि द्विषधातुः उभयपदी अस्ति वा द्वेष्टि द्विष्टः द्विषन्ति इति दृष्टं तदपि अस्ति वा उभयपदी अस्ति वा द्विषधातुः तर्हि आत्मनेपदे स्यात्
हाँ, द्वेक्ष्यते इति स्यात् साधु। द्वेक्ष्यति इति मुद्रितपुस्तके दोषः। भवतु। अत्र लिङ् नास्ति, सिज् अपि नास्ति, अतः अत्र आत्मनेपदं वर्तते, सर्वमस्ति, परन्तु लिङ् नास्ति, सिच् नास्ति, अतः अत्र कित्वं न भवति। एतेन इदं सूत्रं परिसमाप्तं भवति। लिङ् सिचाव् आत्मनेपदेषु। अवगतं वा? इक्समीपात् हलः परः झलादि लिङ् झलादि सिच् आत्मनेपदेषु परतः कितौ भवतः इति इदं सूत्रम्। भित्सीष्ट अभित्त, भुत्सीष्ट अबुद्ध इति, अबुद्ध इति रूपाणि उदाहरणानि। अस्तु, अग्रे उश्च इति सूत्रम्। उहु, कस्य शब्दस्य इदं रूपम्? उहु ऋकारस्य पदच्छेदः। उहु पंचमे भक्तिः एकवचनं च अव्ययम्। लिङ् सिचौ आत्मनेपदेषु झल् कित् सर्वम् अनुवर्तते। का वृत्तिः? ऋवर्णान्तात् धातोः परौ लिङ् सिचौ आत्मनेपदेषु परतः झलादि कितौ भवतः। झलादि इति लिङ् सिचौ इत्यस्य विशेषणम्। ऋकारान्तात् धातोः परः, ऋवर्णान्तात् धातोः परः यः लिङ् भवति एवं झलादि सिच् यदा आत्मनेपदेषु परतः भवति तदा कित् भवति इति सूत्रार्थः। उदाहरणं किम्? डुक्रीकरणे इति धातुः। कृ धातुः अस्ति वा? ऋकारान्तः। ऋकारान्तात् धातोः परः झलादि लिङ् अस्ति वा? शिष्ट, सीयुडागमः सुडागमः त सर्वमस्ति वा? आत्मनेपदम्। आत्मनेपदे झलादि लिङ् किं भवति? ऋकारान्तात् धातोः परः झलादि लिङ् आत्मनेपदेषु कित् भवति। अतः कृषिष्ट। नो चेत् किं स्यात्? कर्षिष्ट इति किमपि अनिष्टं स्यात्, गुणः स्यात् कृषिष्ट। एवं ह्रै धातोः हृषिष्ट इति रूपम्। अवगतं वा? ह्रीहरणे हृषिष्ट, डुक्रीकरणे कृषिष्ट। अस्येव सिच्, यदा क्री धातोः सिज् विधीयते लुङ् लकारः तदा किं रूपम्? अकृत। अकृत अकृशाताम् अकृशत इति रूपम्। एवं वा? लुङ् लकारे अकृत अकृशाताम् अकृशत, अकृथाः अकृशाथाम् अकृध्वम्, अकृषि अकृष्वहि अकृष्महि इति रूपम्। अकृत इति रूपम्। अकृत इति कथं भवति पश्यामः। क्री धातोः अहृत इति रूपम्। किं भवति? कृ धातुः अस्ति, कृ धातोरनन्तरं सिच्, अनन्तरम् आत्मनेपदे त। एवं वा? कृ सिच् त इति स्थिते सिच् प्रत्ययस्य किं भवति? उश्च इति सूत्रेण कित्वं भवति। कित्वे गुणाभावः। गुणाभावः कृ इति धातुः यथा रूपमस्ति तथैव तिष्ठति। अनन्तरं ह्रस्वादङ्ग इति सूत्रम्। झलोझलि इत्यस्य अनन्तरम् इदं सूत्रम्। अष्टमाध्यायस्य द्वितीयपादस्य वा? द्वितीयपादस्य इदं सूत्रम्। झलि परतः ह्रस्वान्तादङ्गादुत्तरस्य सकारस्य लोपो भवति इति सूत्रम्। एतेन सकारस्य लोपः जातः। अकृत अकृत इति रूपम्। अहृत इति। आताम् इति द्विवचने तावत् झलादि प्रत्ययः नास्ति इति कारणेन अकृशाताम् इति रूपम्। तत्र अकृत अकृशाताम् अकृशत, अकृथाः अकृशाथाम् अकृध्वम्,
अकृषि अकृष्वहि अकृष्महि सर्वत्र यत्र यत्र जलादिवर्णः भवति तत्र ह्रस्वादङ्गात् इति सकारस्य लोपः जायते। गुणाभावः तावत् अस्मात् सूत्रात् विधीयते उश्च इति। अवगतं वा? कृषिष्ट कृषिष्ट पहला एग्जाम्पल कृषिष्ट था ना, कृषि। हाँ, वो लिंग लकार का है। लिंग लकार। हाँ, शिष्ट ये आशय लिंग का है। सियुट सुट्ट ता सर्वम शिष्ट। ये लुंग लकार का है, सिच। हाँ, कृ सियुट और सुट्टितो हो से स और त। हाँ, सियुट का यकार का लोप हो गया, लोपो वियोर्वलि। हाँ, कृषिष्ट। कृषिष्ट। अडागमः अस्ति, अतः अयं लुङ् लकारः। अकृत। एवम् अघृत। अवगतं वा? कित्वात् न गुणः, ह्रस्वादङ्गादिति सलोपः। अग्रे यदि झलि इति नास्ति अत्र अस्मिन् सूत्रे, उश्च इत्यस्मिन् सूत्रे झलि इति नानुवर्तेत, तदा किं स्यात्? वरिशिष्ट अवरिष्ट अवरीष्ट वृतो वा इति वा इटः दीर्घः। अत्र पश्यन्तु किमस्ति, वृ धातुः वर्तते। वृ धातोः परः किमस्ति? शिष्ट इति आत्मनेपदे लिङ् लकारः। अस्य इडागमः भवति वृ धातोः। वृ धातोः इडागमे कृते इदानीं झलि झलादि नास्ति, अयं सियुट् झलादिर्नास्ति इति कारणेन गुणो भवति। तेन वरिशिष्ट वृ इत्यस्य गुणः भवति वर्, इडागमः इ, शिष्ट वरिशिष्ट। अवगतं वा? एवं अस्य लुङ्लकारस्य उदाहरणं प्रदर्श्यते, अवरिष्ट अवरीष्ट इति। वृ धातुः इडागमः स्थितः सकारः, आत्मनेपदस्य तकारः। अ वृ इट् सिच् त। एवं स्थिते इडादिस्सिच् अस्ति इति कारणेन, झलादिर्नास्ति इति कारणेन वृ इत्यस्य ऋकारान्तस्य ऋकारस्य गुणो भवति। कित्वा भावात् गुणो भवति वर्। वर् इ स त अवरिष्ट। अस्येव इटः दीर्घो भवति विकल्पेन वृतो वा इति। इटः दीर्घो भवति, अवरीष्ट इत्यपि रूपम्। वरीशिष्ट ये भी होगा क्या? वरीशिष्ट। हाँ, वरिशिष्ट वरीशिष्ट तदपि अस्ति वा पश्यामः। यतोहि अयं से सिचि इति असिचि इति उच्यते तत्र। एकं निमिषं पश्यामः। न लिङि, सत्यं न लिङि इति सूत्रमस्ति। वृतो वा इत्यस्य अनन्तरं न लिङि, लिङ्लकारे दीर्घः नास्ति, अतः एकमेव रूपं वरिशिष्ट। तत्र एकमेव रूपं, लुङ्लकारे रूपद्वयम् अवरिष्ट अवरीष्ट इति। अवगतं वा? आम् भवतु। एतेन उश्च इत्यपि सूत्रं परिसमाप्तम्। उश्च अनन्तरं वागमः। वागमः। गमधातोः विषये किं भवति? विकल्पेन कित् भवति। किं किम् अनुवर्तते? पदच्छेदः कथं? वा इति अव्ययं, गमः इति पंचमी विभक्तिः एकवचनं। लिङ्सिचौ आत्मनेपदेषु झल् कित् सर्वम् अनुवर्तते। कः अर्थः इदानीं? भवन्तः एव वदन्तु। गमः उत्तरस्य गमः उत्तरस्य जलादि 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 लिङ् जलादि सिच् आत्मनेपदेषु परे
कितो भवतः। कित् भवति, कितो हा, भवति। एवं वा? इदानीं गमधातुः यदा आत्मनेपदी भवति, हा, तदा यदा लिङ्लकारः आत्मनेपदे, यदा लिङ्लकारः आशीर्लिङ्, तदा एव यदा लुङ्लकारः आत्मनेपदेषु लुङ्लकारः, तदा यदा झलादि प्रत्ययो भवतः हेतु तदा कित्वं भवति इति उच्यते सूत्रार्थः। इदानीम् अयं गमृधातुः तावत् सकर्मकः दृष्टः, परस्मैपदी च दृश्यते। एवं वा? गच्छति, गच्छतः, गच्छन्ति इति उच्यते सर्वत्र। कथमिदम् आत्मनेपदे कथं गमधातुः कदा भवति? गमधातुः आत्मनेपदे इति चेत् समोगं मृच्छि प्रच्छि स्मरत्यर्तिश्रुविदिभ्यः इति एकं सूत्रं वर्तते। प्रथमाध्यायस्य तृतीयपादस्य 39तमं सूत्रम्। अत्र किमुच्यते? एभ्यः सम् उपसर्गपूर्वकेभ्यः अकर्मकेभ्यः, अकर्मकाच्च इति सूत्रम् अनुवर्तते। तत्र यदा एते धातवः अकर्मकाः भवन्ति सम्पूर्वकाश्च, तदा एभ्यः आत्मनेपदं भवति इति सूत्रार्थः। गमधातुः सकर्मकः अस्ति वा? ग्रामं गच्छति, नगरं गच्छति, सकर्मकः। अकर्मकः कदा भवति? यदा धातोः अर्थः अन्यः एव भवति। संगच्छते, संगच्छते अस्य कः अर्थः? अन्वितो भवति इत्यर्थः। अन्वितः इत्युक्ते मिलितो भवति इत्यर्थः, एकीभवति इत्यर्थः। अत्र अन्वयः इत्युच्यते, अन्वितो भवति इति संगच्छते। संगच्छत्वं संपद संगच्छत्वं नाम किं? मिलकर साथ चले। अत्र धातुः अकर्मकः, अत्रापि संगच्छध्वम् इति आत्मनेपदप्रत्ययः। एवं च यदा गमधातुः अकर्मको भवति सम्पूर्वकश्च, तदा आत्मनेपदं भवति इति सूत्रार्थः। समोगं मृच्छिभ्यः, समोगं मृच्छि प्रच्छि स्वरति अर्ति श्रु विद् इति एतेभ्यः धातुभ्यः किं भवति? आत्मनेपदं भवति समुपसर्गपूर्वकम्, यदा एते अकर्मकाश्च भवन्ति। एवं च गमधातुः यदा सम्पूर्वकः भवति, अकर्मकश्च भवति, तदा आत्मनेपदम् इति नियमः। अवगतं वा? ये सूत्र में अकर्मक किधर लिखा है? अनुवृत्ति से आ रहा है। अनुवृत्ति से अकर्मकाच्च, इस सूत्र से अकर्मकात् इति अनुवर्तते। ओके। 28वां जो सूत्र है वो अकर्मकाच्च है। उसके बाद जो सकर्मका समोगम मृच्छि ये सूत्र है। सुवृत्ति देखें, गमेः और ये 29 है। गमेः धातोः परौ लिङ् सिचौ आत्मनेपदेषु झलादि वा कितौ भवतः। गमधातोः परौ लिङ् सिचौ आत्मनेपदेषु झलादि वा कितौ भवतः। अवगतं वा सूत्रार्थः? गमधातोः परः यदा लिङ् झलादिर्भवति, यदा च सिच् झलादिर्भवति, आत्मनेपदेषु परतः तस्य कित्वं भवति इति उच्यते। उदाहरणं किम्? लिङ्लकारस्य उदाहरणं पश्यामः। संगसीष्ट संगंसीष्ट इति वा इति विकल्पेन कित्वं विधीयते, एवं वा? वागमः इत्यत्र विकल्पेन कित्वं भवति इति उच्यते, वा कित्वं भवति। एवं च सम्पूर्वक गमधातुः अनन्तरं सीष्ट, सीष्ट इति आशीर्लिङ्, आत्मनेपदमपि अस्ति, एवं वा? यदा कित्वं भवति, कित्वं सीष्ट इति आशीर्लिङ्गः झलादि आशीर्लिङ्गः कित्वं भवति, तदा मकारस्य लोपो भवति।
अनुदात्तोपदेश वनति तनोत्यादीनाम् हाँ, अनुनासिकलोपो झलिक् इति एकं सूत्रम्। तस्मात् सूत्रात् मकारस्य लोपः एकवारं भवति। कदा भवति तत् सूत्रं पश्यन्तु। उपदेशे यः अनुदातः, अनुदात्तोपदेश वनति तनोति, एतेषां धातूनां वनति तनोत्यादीनाम् अनुनासिकलोपः झलिक् इति सूत्रम्। अनुदात्तोपदेश कुत्र अस्ति? षष्ठाध्यायस्य चतुर्थे पादे इदं सूत्रम्। अनुदात्तोपदेश वनति तनोत्यादीनाम् इति प्रायेण 40 तत्र एतेषां झलादौ कितिङ् इति अयं कित् अस्ति वा? सीष्ट इति कित् जातः। यस्मिन् पक्षे सीष्ट इति लिङ्गः कित्वं भवति, झलादिरपि अस्ति किदपि अस्ति इति कारणेन मकारस्य लोपः जायते, संगसीष्ट इति भवति। यस्मिन् पक्षे कित्वं नास्ति तदा मकारः तथैव भवति, तस्य मकारस्य अनुस्वारो भवति, संगम सीष्ट इति रूपम्। अवगतं वा? संगसीष्ट संगसीयास्तां संगशीरन् इति एकं रूपं, संगम सीष्ट संगम शीयास्तां संगम शीरन् इति अन्यत्। एवमेव लुङ्लकारे समगत इति एकं रूपं, समगंस्त इति अन्यद् रूपं। सम्पूर्वकस्य गमधातोः लुङ्लकारः मध्ये सिच् सकारः, एवं वा? इदानीम् एकं वदन्तु, लुङ्लकारः यदा गमधातोः शुद्धः आत्मने परस्मैपदे लुङ्लकारे किं रूपं गमधातोः? गच्छति गच्छति इति लट्लकारः। लुङ्लकारे किं रूपं? अगमत् अगमताम्। अगमत् इति रूपं। किं भवति अगमत् इत्यत्र? सिच् सकारः कुत्र न श्रूयते, कुतो न श्रूयते? झलो झली से होगा। नहीं, झलो नहीं है तो हस्वादंगात् नहीं, हस्वादंगात् नास्ति। अयं धातुः कीदृशः? उपदेशे कीदृशः अस्ति? अनुबन्धः कः अस्य? गमलु गमलु गच्छ। अच्छा, निर्दित् पुषादि द्युतादि द्वितः परस्मैपदेषु। पुषादि द्युतादि द्वितः परस्मैपदेषु, इसलिए अंग प्रत्यय आता है। सो अगम और अत, अगमत्। तद् अयम् अंग प्रत्ययः कदा भवति? परस्मैपदेषु भवति। परस्मैपदे परस्मैपदेषु अंग भवति। अत्र आत्मनेपदम् अस्ति इति कारणेन अंग न भवति, अतः सिजेव भवति। तस्य सिचः कित्वम् अनेन विधीयते। यदा कित्वं विकल्पेन भवति तदा यस्मिन् पक्षे भवति तदा मकारस्य लोपः भवति। समगत इति रूपम्। यस्मिन् पक्षे कित्वं नास्ति तदा समगंस्त इति रूपम्। अवगतं वा? एक में ह्रस्वादंगात् से लोप हो जाएगा समगत। नहीं, अत्रापि कित्वात् अनुदात्तोपदेश वनति तनोत्यादीनां। उसके बाद वो ह्रस्वादंगात् से लोप होगा ना। तस्य अनन्तरं सत्यं सत्यं तदनन्तरं ह्रस्वादंगात् इति सलोपः। कित्वपक्षे अनुनासिकलोपो भवति अनुदात्तोपदेश वनति तनोत्यादीनाम् इति सूत्रेण। षष्ठाध्यायस्य चतुर्थपादस्य 37तमं सूत्रम्। अवगतं वा? संगसीष्ट संगंसीष्ट समगत समगंस्त इति। एतेन वागमः इति सूत्रमपि परिसमाप्तं भवति। वागमः हनस्सिच् इति सूत्रम् अग्रे पश्यामः। अत्र अद्य तावत् अत्र विरमामः।
एक प्रश्न पूछ लूं क्या? हाँ हाँ, वो शुरू में जो आप कारिका पढ़ते हैं, वो कारिका नहीं, जो मंगल आचरण में पढ़ते हैं ना, उसमें इष्टि और उपसंख्यानम आता है। मैं एक्चुअली पुराना वीडियो देख रहा था आपका, तो इष्टि और उपसंख्यानम में क्या फर्क है? इष्टि और उपसंख्या, हाँ अत्र मंगलाचरण में छठा श्लोक है। सत्यं सत्यं सत्यम् इष्ट्युपसंख्यानवति शुद्धगणा विवृतगूढ़सूत्रार्थ इति तत्र कारिका। इष्टि का मतलब क्या है? जो सूत्र से प्राप्त नहीं है, एवं वा? सूत्राक्षर में जो कहे कहे गए हैं, हाँ, और उसमें वो प्राप्त ना हो। और उपसंख्यान जो वार्तिकों द्वारा कहा गया है, वार्तिक आप द्वारा कोई कहा कोई गया हो। एग्जांपल दे सकते हैं क्या कि ये इष्टि है और ये उपसंख्यान है? हाँ हाँ, है। एकं निमिषं वदामि, एकं निमिषं तिष्ठतु। सूत्रेण असंगृहीतं लक्ष्यं येन संगृह्यते। उदाहरणार्थं तत्र अस्य उपसंख्यानं वक्तव्यम् अथवा इदं वक्तव्यं, हाँ नहीं, ज्यादा दूर नहीं है। इष्टि और उपसंख्यान जो है बहुत अलग अलग शब्द नहीं है। उदाहरणार्थम, जो इष्ट है उसी का उपसंख्यान करते हैं। जो सूत्रों से प्राप्त ना हो वो सारी बात, जैसे हम 3 शब्दों से उसका संग्रह करते हैं जो सूत्राक्षर से नहीं मिल रहे हों, उसको कुछ जगहों पे वक्तव्यम इस रूप से करते हैं, कुछ इष्यते इस शब्द से इसका जिक्र करते हैं, और कुछ जगहों पे ऐसे उपसंख्यान करना है इन शब्दों से करते हैं। तो इसी का ये तीन तीन अलग अलग शब्द हैं, इष्टि और उपसंख्यान और वक्तव्यम। ये 3 शब्द हैं जिसको हम वार्तिककार हर जगह उसका उपयोग करते हैं। तो इसका 2 शब्दों का इन्होंने यहाँ पर ले लिया है, इष्टि और उपसंख्यान। वक्तव्यम भी इसी में आ जाएगा। इष्टि शायद कुछ ऐसा तो नहीं है कि इष्टि सिर्फ महाभाष्य में जो है वो इष्टि है, या अच्छा इष्यते भी तो बोलते हैं ना? हाँ, इष्यते तो इष्यते वार्तिक में भी बोलते हैं। है। तो क्या है, 3 शब्दों का उपयोग करते हैं जब सूत्राक्षर से ना मिल रहे हों कार। जब सूत्रकार जो करते हैं सूत्र, हाँ जी। उसमें ये 3 जो अंश छूट गए हों, समझ लीजिए कुछ धातुओं का ग्रहण सूत्रकार ने नहीं किया है। जैसे आप आज हमने पढ़ा ये समोगम ऋच्छिभ्याम, ये सूत्र है। समपूर्वक गम धातु और ऋच्छ धातु, इन दोनों का ही पाठ किया है सूत्रकार ने, परंतु उस बाद में वार्तिककार जो है उसको ये जोड़ते हैं, गम ऋच्छि प्रच्छि स्वरति अर्ति श्रु विद, ये सारे धातुओं को वो ग्रहण करते हैं। इसको आप वक्तव्यम इस शब्द से भी ग्रहण कर सकते हैं। एतेषां धातूनाम अपि आत्मनेपदम इष्यते, इस शब्द से इष्टि से भी आप इसका ग्रहण कर सकते हैं। एतेषामपि उपसंख्यानम कर्तव्यम, इससे भी हम इसका ग्रहण कर सकते हैं। ये 3 अलग अलग शब्द हैं जोड़ने के लिए। तात्पर्य तो तीनों का यही है, एक ही है, अलग अलग मतलब नहीं जैसे है। वा और अन्य तरस्याम होता है कि कभी वहां यूज किया वही पर्यायवाची पद है। Okay. वा है, अन्यतरस्याम है, विकल्प, ऐसे जैसे वो अलग अलग शब्दों से पर्यायवाची पदों से व्यवहार करते हैं, वैसे यहाँ पर इष्टि, उपसंख्यान, वक्तव्यम, ये वही है। तो ये वक्तव्यम, जहां पर वक्तव्यम इस शब्द से कहा गया हो उसका भी यहाँ पर ग्रहण होगा। उपसंख्यान कर्तव्यम इस शब्द से जहां जहां पर महाभाष्यकार ने या वार्तिककार ने उसका व्यवहार किया है तो उसका भी ग्रहण होगा। इष्यते इस शब्द से जहां जहां व्याख्यान किया है तो उसका भी ग्रहण होगा। इष्टि और उपसंख्यानवती, ये सब कुछ है। इष्टिवती कर सकते थे या उपसंख्यानवती कर सकते थे, उन दोनों का ही जिक्र कर लिया, वो छंद पूर्ण होने के लिए। ठीक। ये सब पर्यायवाची पद ही है, इष्टि उपसंख्यान सब। हाँ जी, हाँ। तत्र इदमेकं पृष्टमासीत् मया। तत्र इको झल् इत्यत्र तत्र झलादिविशेषणत्वं कथं भवति इति
चिन्तयन्तु इति मया उक्तमासीत्, चिन्तितं वा? झलन्तविषयः फैण्ड् औट् महोदय, हा? उत्तरं न जानामि। न एवं वा? तत्र एवं मया चिन्तितं, तत् पुनः परिशीलनीयं। यतोहि झलन्तः इति यदस्ति तत् कदा भवति? इकः उत्तरस्य झलादि सन् किद् भवति इति उच्यते। अयम् अपेक्षितः सूत्रार्थः। झलादि सन् किद् भवति इति अपेक्षितः सूत्रार्थः। परन्तु झलादित्वं न सिद्ध्यति इति आक्षेपः। कुतः? यत्र विशेषणं भवति तद् विशेषणम् अन्तस्य भवति, आदेर्न भवति इति येन विधिस्तदन्तस्य इति नियमः वर्तते इति उक्तम्। अयं विशेषणनियामकं यदस्ति सूत्रं तदेव अत्र बाधकं वर्तते। एवं वा? तत्र चिन्तितम् अस्माभिः। झलन्तः सन् इति वक्तुं शक्यते, परन्तु झलादिः सन् इति वक्तुं न शक्यते इति येन विधिस्तदन्तस्य इति। झलन्तः सन् कदा भवति इति चेत् यदा सनः अकारस्य लोपः भवति तदा भवति। लोपः कदा भवति? यदा आर्धधातुकप्रत्ययः कश्चन सन्नन्तात् धातोः परः कश्चन आर्धधातुकप्रत्ययः भवति तदा अकारलोपे जाते, अतो लोपः इति अकारलोपे जाते झलन्तः सन् इति वक्तुं शक्यते। एवं वा? इदानीं योऽयम् अकारलोपः स कुत्र वर्तते अथवा कदा भवति? आर्धधातुकप्रत्यये परे भवति। एवं वा? इत्युक्ते तद् बहिरङ्गं कार्यं वर्तते। अन्तरङ्गं कार्यं किं क्रियते? सनः कित्वं विधीयते। इकः परस्य झलादि सन् किद् भवति इति अन्तरङ्गं कार्यं कित्वं, बहिरङ्गं कार्यम् अकारलोपः। असिद्धं बहिरङ्गम् अन्तरङ्गे इति परिभाषा बलात् यद् बहिरङ्गं कार्यं वर्तते झलादिलोपः, तत् इको झल् इति सूत्रे अतो लोपः इति लोपः तत् कित्वे कर्तव्ये असिद्धं भवति। असिद्धं भवति नाम लोपः असिद्धो भवति इति नाम अकारान्तः सन् इति भवति। इत्युक्ते झलन्तः सन् कुत्रापि नास्ति इति। अंतरंगकार्य बहिरंगकार्य को अंतरंगे कर्तव्ये बहिरंगं कार्यम् असिद्धं भवति इति। बहिरंगं कार्यम् अतो लोपः इति अकारलोपः, तत् कार्यम् असिद्धं भवति कदा? इको झल् इति अंतरंगे कार्ये कर्तव्ये। बहिरंगस्य लोपस्य असिद्धत्वात् अकारलोपः असिद्धो भवति इति अकारान्तः सन् इति भवति। अकारान्तः सन् यदा भवति तदा झलन्तः सन् इति विशेषणं न कुत्रापि भवति, लोपे जाते अपि। अतः इको झल् इति सूत्रं तावत् तत्र अविशिष्टमेव भवति, असम्भवात्। कुत्रापि सम्भवः नास्ति झलन्तः सन् इति। अन्यथापि एकं व्याख्यानं कर्तुं शक्यते। अयमेकः प्रकारः असिद्धं बहिरङ्गम् अन्तरङ्गे इत्यनेन अत्र झलन्तः सन् नास्ति इति वक्तुम्। अन्यः एकः प्रकारः वर्तते। कः असौ इति चेत् स्थानिवद्भावेन अत्र अकारलोपः यः अस्ति स परनिमित्तकः, आर्धधातुकनिमित्तः सन् प्रत्ययस्य अकारस्य लोपः। एवं वा? सन् प्रत्ययस्य अकारस्य लोपः क्रियते। अतो लोपः आर्धधातुके परे अकारान्तस्य अङ्गस्य लोपो भवति इति सूत्रे। अतो लोपः अयं परनिमित्तकः अजादेशः। पूर्वविधौ कर्तव्ये अथवा पूर्वस्मात् विधौ कर्तव्ये। इकः उत्तरस्य झलादिः सनः कित्वे कर्तव्ये किं भवति? स्थानिवत् भवति। स्थानिवत् भवति नाम अकारान्तत्वं भवति अथवा अजन्तत्वं भवति। एतेनापि तत्र झलन्तः सन् इति वक्तुं न शक्यते।
यत्र यदा यदा इको झल् इति सूत्रं प्रवर्तते तदा तदा स्थानिवद्भावेन अकारलोपः स्थानिवद्भवति। तेन झलन्तः सन् इति वक्तुं न शक्यते, अजन्तः एव सन् भवति। असिद्धं बहिरङ्गमन्तरङ्गे इत्यनेनापि अथवा इति परिभाषाबलेनापि तत्र झलादिः सन् सिद्ध्यति। एवमेव स्थानिवद्भावेनापि झलादिः सन्, झलन्तः सन् इति वक्तुं कुत्रापि नास्ति, असम्भवात् अन्तविशेषणं नास्ति। अवगतं वा? एवं चिन्तितं, भवन्तः चिन्तयन्तु इति मया लिखितमस्ति। भवतु भवतु, अत्र विरमामः।